व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्ण अमलानश्रीरमृतवृषदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य चतुर्थपादस्य विचारः चलति। तत्र लः कर्मणि च भावे चाक्रमकेभ्यः इति सूत्रविषये विचारः प्रवर्तते महाभाष्यदृष्ट्या। पूर्वं ह्यस्तने तत्र काशिका दृष्ट्या एतस्य व्याख्यानं विहितमासीत्। अद्य भाष्यदृष्ट्या विचारः क्रियते। एतस्मिन् विषये सूत्रे एव विचारयति कैयटः। केचित् ल इति प्रथमां व्याचक्षते अपरे षष्ठीं लस्य य आदेश इति तत्र लकारः द्विविधः तिङ्भावि अतिङ्भावि इति। तत्र तिङ्भाविनः कृत संज्ञा निषेधात् कर्तरिकृत् इत्यनुपस्थानात् स्वार्थे भावे विधानं प्राप्नोति। अतिङ्भावनस्तु कर्तरिकृत् इति वचनात् कर्तर्येव साधुत्वं प्राप्नोति इति वचनम्। अत्र लः कर्मणि च भावे चाक्रमकेभ्यः इति सूत्रं किमर्थम् उपदिष्टम् इति विषये कैयटः सुस्पष्टं व्याख्याति। सः कथयति अत्र लः कर्मणि च भावे चाक्रमकेभ्यः इति सूत्रे लः इति यत् पदं वर्तते तत्षष्ठ्यन्तं प्रथमान्तं वा इति विषये पूर्वं जिज्ञासा भवति। एतस्मिन् विषये केचन एवं भूताः विद्वांसः ये लः इति प्रथमान्तं मन्यन्ते, केचन च एवं भूताः ये लः इति पदं षष्ठ्यन्तं मन्यन्ते। तर्हि अत्र किं भवति अनेन? अत्र यः लकारः तत्र लकारः द्विविधः कथितः वर्तते तिङ्भावि। यस्य स्थाने अग्रे तिङ्गादेशः स्युः एवं भूतः लकारः। अपरश्च अतिङ्भावि यस्य स्थाने तत्र तिङ्गादयः न भवन्ति एवं भूतः कश्चन एवं भूतः वर्तते। तत्र यः तिङ्भावि लकारः वर्तते तत्र कृत तिङ् इति सूत्रेण कृत संज्ञा निषेधः भवति। तिङ्भाविनः ये लकाराः कृद्भिन्नाः तिङ्भिन्नाः तिङ्भाविनः ये लकाराः तेषां कृत इति संज्ञा न भवति। कृत तिङ् धातु इत्यधिकारे विहिताः तिङ्भिन्नाः प्रत्ययः कृत संज्ञा स्युः इत्युच्यते। तिङ्भिन्नानां तिङ्भाविनः ये लकाराः तद्भिन्नाः ये प्रत्ययाः धातोः विहिताः तेषां कृत इति संज्ञा भवति। एवं तस्य अर्थः जायते। ये अतिङ्भाविनः सन्ति तो ये तत्र अतिङ्भाविनः सन्ति तेषां तत्र कर्तरिकृत् इति सूत्रेण कर्तरि विधानं भवति, यतोहि तेषां कृत संज्ञा जायते। तो अत्र ये तिङ्भाविनः लकाराः सन्ति तेषां कृत संज्ञाः निषेधात् कस्मिन् अर्थे तेषां प्रवृत्तिर्भवेत् नाम उच्यते स्वार्थे।
अनिर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इति रीत्या अत्र लकाराणां विधानं स्वार्थे भवति अर्थात भावे भवति। एवं ये तत्र अतिङ् भाविनः लकाराः सन्ति तेषां कर्तरि कृत् इति सूत्रेण नारायणे कृदतिङ् इति सूत्रेण कृत्संज्ञायाः निषेधभावात् तेषां कृत्संज्ञा भवति इत्यर्थः। इदो तिङ् भिन्नत्वं तेषु गम्यते। तो एवं रीत्या सामान्येन वर्तमाने लट् प्रभृतयः ये लकाराः भवन्ति ते भावे भवितुमर्हन्ति अथ च कर्तरि भवितुमर्हन्ति। एवं तत्र सिद्ध्यति। अतः अत्र कर्मणि ते भवन्ति वा न वा भवन्ति एतस्मिन् विषये ज्ञापनार्थं व्यवस्थार्थं एतत् परिभाषा सूत्रम् उपस्थापितं वर्तते भगवता पाणिनिना। एतस्मिन् विषये नागेशभट्टस्यापि किञ्चित् चिन्तनमस्ति, तदपि अवलोकनीयमस्ति। किञ्च तच्चिन्तनं केचिदिति मत विषये अत्र यत् कैयटेन व्याख्यातं तद्विषये वक्ति नागेशः उच्चारणार्थ अकारेण सूत्रे लस् इति षष्ठ्येकवचनवत् प्रथमैकवचनं जातौ। अर्थात ल इति प्रथमान्तं पदं कथं भवितुमर्हति। यतो ल इत्यत्र ल हकारः भवति अवशिष्टाः लकारः स हल वर्तते। तर्हि ल इति प्रथमान्तं पदं कथं भवितुमर्हति इति विषये व्यवस्थापयति। उच्चारणार्थक आकारेण स ल इति भवति। सः ल केवलं लकार मात्रम एव कथयति, न तु अकारान्तं लकारं कथयति। अकारस्य उच्चारणार्थत्वात्। यतो हि तत्र भाष्यकारेण उक्तं वर्तते न पुनः अजमन्तरेण उच्चारणमपि संभवति। यतो हि अस्माकं यत् सामर्थ्यं मानवानां वर्तते तत् एकमात्र न्यूनोच्चारण सामर्थ्यं नास्ति। एकमात्रिकोच्चारणमेव वयं कर्तुमर्हामः। अतः अर्धमात्रिकस्य उच्चारणम् असम्भवम् अस्माकं सामर्थ्यात् बहिर्भूतात्। समाद्धेतोः अत्र उच्चारणार्थः यदा अकारः क्रियते यस्य स्वतः निवृत्तिर्भवति और नासिकत्वाद् वा निवृत्तिर्भवति इत्यपि मतद्वयमस्ति इति कृत्वा अत्र लः इति प्रथमान्तं पदं भवितुमर्हति। तत्र लः इति जातौ एकत्वम् आदाय तथा वक्तुं शक्यते। एवं लस्य इत्यापि षष्ठेक वचन प्रामाणात् प्रथमैक वचनं जातौ अत्र वर्तते। एतावांश्च लः यदुत् परस्मैपदमिति भाष्ये परस्मैपदादि शब्दानां तद्विषये लक्षण इति वक्तुं शक्यते इति मतमस्ति प्रथमान्तवादिनां। ये सन्ति तत्र षष्ठ्यन्तवादिनः तो लस्य प्रयोग समवायित्वात् तस्यार्थ कथनं व्यर्थम्। लस्य इति प्रयोग असमवायित्वात् तस्यार्थ कथनं व्यर्थम्। भाष्ये लक्षण प्रसंगः इति भावः। अर्थात लस्य इति षष्ठ्यन्तं पदम् इति विषये तत्र अपरे षष्ठीं लस्य यः आदेशः तत्र लकारः एवं रूपेण तत्र उच्यते। लस्य प्रयोग असमवायित्वात् तस्य अर्थकथनम् अनावश्यकमस्ति इति अर्थकथनं तस्य नास्ति। भाष्ये लक्षण प्रसंगस्य इति भावः। वर्तमाने लट् इत्यादौ प्रतिज्ञा प्रापित द्योतकत्वं यथा लकारस्य तथा अत्रापि भविष्यति। वर्तमाने लट् इत्यत्र या लट् लकारः विधीयते तो प्रतिज्ञा प्रापित द्योतकत्वं यथा लकारस्य तथा तत्र वर्तते यथा लकार तथा अत्रापि द्योतकत्वं भवितुमर्हति। अत्र
किम मतम युक्ति संगतम प्रथमांतम इति मतम षष्ठ्यंतम वा इति मतम यतो हि मतद्वयस्य प्रदर्शनम अत्र प्रदीपकारेण विहितम किंतु प्रदीपकारेण कश्चन निर्णयः नोपत्तः किंतु नागेशभट्टः कथयति लह इति प्रथमान्तमेव आद्यमतमेव युक्तम् इति भक्ति अन्तेपि वाक्यैकदेश न्यायेन प्रयोगस्य लक्षणया समत्वात् इति लक्षणया तत्साधुत्वं भक्ति इत्थमत्र उभयोः तत्र मतयोः प्रामाण्यं यथा कथञ्चित् वक्तुं शक्यते किन्तु आद्यं मतं युक्तिसङ्गतमस्ति इति कैयट नागेशः प्रतिपादयति। अधुना तावत् भाष्यकारः कथयति किमर्थमिदमुच्यते एतत् सूत्रं किमर्थमस्ति इदं नाम वक्ष्यमाणाभिप्रायः यत् एतत् सूत्रविशेषः किमर्थमुक्तः इति तत्र प्रश्नः। समाधानं वदति ल एतेषु साधनेषु यथा स्यात् ल अर्थात् लकारः एतेषु साधनेषु ल इति लकारः एतेषु साधनेषु अर्थात् कर्तृकर्म भावेषु यथा स्यात् तथा यया रीत्या भवितुमर्हेत् कर्तरिकर्मणि च भावे कर्तरिकर्मणि च भावे च अकर्मकेभ्यः एवं रूपेण एतस्य व्याख्यानं वयं कर्तुमर्हामः यत् लडादयः प्रभृतयः लकाराः वर्तन्ते ते कर्तरि भवन्ति कर्मणि भवन्ति भावे चकारात् अकर्मकेभ्यः भावे कर्तरि च भवन्ति एवं एतस्य स्वरूपं सिद्ध्यति। तत्र एतदर्थम् एतत् सूत्रमस्ति इति कथनस्य आशयः। किन्तु अत्र कश्चन मतं कस्यचित् मतम् उपस्थाप्य भाष्यकारः वदति नैतदस्ति प्रयोजनं भावकर्मणोः आत्मनेपदं विधीयते शेषात् कर्तरि परस्मैपदे एतावांश्च लकारः यदुत परस्मैपदम् आत्मनेपदं च स च अयम् एवं विहितः। किं तात्पर्यम् अर्थात् भाव कर्मणो इति सूत्रेण आत्मनेपदं विधीयते शेषात् कर्तरि परस्मैपदम् इति सूत्रेण परस्मैपदं विधीयते अर्थात् यदा भावे कर्मणि च लकारः तदा आत्मनेपदम् यदा कर्तरि लकारः तदा परस्मैपदम् एतावांश्च लकाराः यदुत परस्मैपदम् आत्मनेपदं च एतावांश्च लकाराः यः वर्तते तत्र कर्तरि परस्मैपदम् कर्मणि भावे च आत्मनेपदम् स च अयम् एवं विहितः एवं विहितः अर्थात् अनेन सकर्मकेभ्यः धातुभ्यः विहिताः ये लकाराः तेषां स्थाने तेषां विधानं कर्तरि भवति कर्मणि च भवति ये च लकार तत्र एवं भूताः ये लकाराः ये कर्तरि भवन्ति आत्मनेपदनिमित्तहीनाः ये धातवः तेभ्यः तत्र कर्तरि परस्मैपदं भवति इति एवं तत्र चिन्तितम्। अत्रापि कैयटः प्रतिपादयति असति अस्मिन् सूत्रे भावकर्मणोः आत्मनेपदविधानात् शेषरिति परस्मैपदविधानात् लकारस्य भावकर्मकर्तारः अर्थाः अनुमास्यन्ते अर्थात् भावकर्मणोः इति सूत्रं कर्मणि भावे च आत्मनेपदस्य नियमनं विदधाति शेषात् कर्तरि परस्मैपदस्य नियमनं विदधाति एवं विधान सामर्थ्यात् लकारस्य भावः कर्म कर्ता एते अर्थाः भवन्ति इति अनुमानं कर्तुं शक्यते। लकारस्य पृथक्तया लकारस्य प्रयोगासमवायत्वात्
तत्र यः लकारः वर्तते तस्य प्रयोगे स्वरूपं नैव दृश्यते इति कृत्वा प्रयोगस्य तत्र असमवायः भवति, समवायः न भवति। लादेशानाम् एव एते अर्थः भविष्यन्ति। एते अर्थः अर्थात् भाव कर्म कर्तारः एते अर्थः कस्य भवन्ति? तत्र तिङाम् भविष्यन्ति। लादेशानां तिङाम् एते अर्थः अनुमास्यन्ते। लकारस्य प्रयोगसमवायात् लादेशानामेव एते अर्थः भविष्यन्ति इति प्रतिपादितम्। तेन एतद् एवं न शङ्कनीयं यत् यदर्थे लकारः तदर्थबोधकाः अत्र तिङः कथं स्युः। तत् कारणं वर्तते यत् आदेशाः अस्थानिनः गुणं धारयन्ति इति कृत्वा अत्र लकाराणां विधानं यस्मिन् यस्मिन् अर्थे भवति तत्तदर्थस्य वाचकः एते तिङः अपि भवन्ति इति ज्ञातव्यम् वर्तते। एतावांश्च लकारः यदुत परस्मैपदम् आत्मनेपदं च। एतावांश्च लकाराः ये सन्ति तदा तो एतावांश्च लकारः इत्यनेन कस्य ग्रहणम्? यदुत परस्मैपदम् आत्मनेपदं च। परस्मैपदस्य ग्रहणं भवति, आत्मनेपदस्य च ग्रहणं भवति, अन्यस्य कस्यचित् न भवति इत्यर्थः। अनेन यः आम विषयोऽपि लकारः विद्यते तस्य दोषः नास्ति, तस्य लुकापहारात्। यतोहि आम प्रत्ययप्रयोगस्य इति सूत्रेण अत्र तथा किञ्चानुप्रयुज्यते लिट् इति सूत्रेण। एवं एतानि सूत्राणि सन्ति यानि तत्र आम विषयेऽपि लकार विधानं विदधति, किन्तु तत्र दोषः न भवति तस्य लुका अपहारात्। अनुप्रयोगेण लकारेण भावादीनां प्रतिपाद्यत्वात्। अनुप्रयोगेण प्राप्ताः ये लकाराः तैः भावादीनां भावकर्तृकर्मणां यत् प्रतिपादनं तत्रैव प्रतिपादितं भवति। अतः पुनरपि तस्य प्रतिपादनस्य आवश्यकता न भवति इत्यर्थः इति तस्य तात्पर्यम् आयाति। एतस्य विषये भाष्यकारः कथयति वार्तिकम् उपन्यस्य अत उत्तरं पठति लग्रहणं सकर्मक निवृत्त्यर्थम्। लग्रहणं सकर्मक निवृत्त्यर्थम्। लग्रहणं क्रियते किं प्रयोजनं? सकर्मक निवृत्त्यर्थं। सकर्मकाणां भावे लह मा भूत्। सकर्मक धातुभ्यः भावे लकारः न भवेत् इति कृत्वा एतत् तादृशं सूत्रं वर्तते। यत् तत्र लकाराः सकर्मकेभ्यः कर्तरि कर्मणि च स्युः, रकर्मकेभ्यः भावे कर्तरि च इति प्रतिपादितम्। लग्रहणम् इति विषये अत्र कैयटः किञ्चित् चिन्तयति। सः कथयति यदि इदं नारभ्येत तदा यथा भावे विधीयमानाः घयादयः सकर्मकेभ्यः भवन्ति ओदनस्य पाकः सूत्रस्य कृतिः तथा भावकर्मणो इत्यनेन भावे आत्मनेपदं सकर्मकभ्योऽपि स्यात् ततश्च पच्यते यवागुं देवदत्तेन इत्यपि स्यात्। अर्थात यथा अत्र यदि एतत् सूत्रम् अर्थात् लः कर्मणि इति सूत्रं नारभ्येत तदा यथा भावे विधीयमानाः घ्रयादयः सकर्मकेभ्यः भवन्ति ओदनस्य पाकः सूत्रस्य कृतिः तथैव भावकर्मणोः इत्यनेन भावे आत्मनेपदं सकर्मकेभ्यः भवन् स्यात् तस्य पच्यते यवागुं देवदत्तेन इति प्रयोगः न स्यात् अपितु पच्यते यवागुः देवदत्तेन इति स्यात्। अतएव तादृशम् उक्तमस्ति। एतस्य सूत्रस्य प्रत्याख्यान विषये अपि किञ्चित् चिन्तनं वर्तते। तत्र नारायण भाष्यकारः कथयति यदि पुनः तत्रैव अकर्मक ग्रहणं
क्रियेत, अर्थात भाव कर्मणो रकर्मकात् इत्येवं करिष्येत। कथम तत्र कार्यं स्यात्? यदि पुनः तत्रैव अकर्मग्रहणं क्रियेत तत्र अकर्मग्रहणं करणीयं वर्तते। उक्तं तत्र न च इहापि क्रियते भावे चाकर्मकेभ्यः इति, तत्र भावे च अकर्मकेभ्यः इत्युक्तं वर्तते। एवं अग्रे तत्र चिन्तनमस्ति। न च इहापि क्रियेत भावे चाकर्मकेभ्यः परार्थमेतद् भविष्यति, एतत् परार्थं भविष्यति। तयोरेव कृत्यक्त खलार्थः, तयोरेव भाव कर्मणो एव कृत्य प्रत्यक्त प्रत्यखलर्थक प्रत्ययः भवन्ति, एते भावे च अकर्मकेभ्यः इति अत्र उच्यते। एतस्मिन् विषये तत्र भाष्यकारः कथयति, एवमपि यावत् इह लग्रहणं तावत् अकर्मग्रहणं, यावत् लग्रहणं तावत् अकर्मग्रहणं करणीयं भवति। एवा लग्रहणं क्रियते तत्र वा अकर्मग्रहणं को अन्यत्र विशेषः। यह तत्र लग्रहणं क्रियते तत्र वा अकर्मग्रहणं क्रियते। तो एवं एतद् विषये उच्यते यत् परार्थमेतत् तयोरेव कृत्यर्थः इति भावे च अकर्मकेभ्यः, अकर्मकेभ्यः भावे चकारात् कर्तरि लकारः भवन्ति। एवमपि यावदिह लग्रहणं तावत् अकर्मग्रहणं ये वा लग्रहणं क्रियते तत्र वा अकर्मग्रहणं कोऽन्यत्र विशेषः। अस्मिन् एतस्मिन् अस्त्रे कः विशेषः भवति, किम् अधिकतया प्रतिपादनं भवति इति चिन्तनमस्ति कस्यचित्। गृहे तावत् एतस्मिन् विषये उच्यते, अत्र विषये या एवमपि यावदिह लग्रहणं तत्र अकर्मग्रहणं इह वा लग्रहणं कृते तत्र वा अकर्मग्रहणम् इति विषये तत्र यत् प्रतिपादनं वर्तते भाष्यकारस्य तस्मिन् विषये अत्र कथयति कैयटः, कर्मणि च भावे चाकर्मकेभ्यः इत्येतत् अत्र प्रदेशे द्वाभ्यामपि वक्तव्यम्, अर्थात् अकर्मकेभ्यः सकर्मकेभ्यः च। त्वया तु ल इत्येतत् पदमत्र कर्तव्यं, ल इत्येतत् पदं कर्तव्यम्। मया भावकर्मणो इत्यत्र अकर्मग्रहणम् इति पदेन पदस्य साम्यं मात्रालाघवं तत्र न विवक्षितं, मात्रालाघवं विवक्षितं न भवति इत्थमत्र प्रतिपादितम् अनेन कैयटमहोदयेन। नागेशः अत्र कथयति, तयोरेव कृत्यर्थः इति सूत्रम् अत्र एतस्मिन् प्रदेशे यथा उक्तं यत् इत्यत्र किमस्ति, अकर्मग्रहणम् इति पदेन पदस्य साम्यं जायते, मात्रा लाघवं तत्र विवक्षितं न भवति इति प्रतिपादनम्। अत्र यत् कैयटस्य कथनं वर्तते यत् इत्येतदत्र प्रदेशे इति तयोरेव सूत्रार्थम् इत्यर्थः। तो इत्थम् अत्र कैयट नागेशः कथयति, तयोरेव इति सूत्रार्थम् इत्यर्थः। पदेन पदसमुदायात्मके सूत्रे भगवान् मात्रा लाघवं नाद्रियते इति भावः। एवं एतस्य प्रतिपादनं वर्तते। सूत्र प्रत्याख्यान विषये अत्र यद् उपपादितं भाष्यकारेण तस्मिन् विषये नागेशः वदति,
तयोरेवित सूत्रार्थ वितरत पदेन पद सात्विके सूत्रे भगवान मात्रा लाघवम नाद्रियते इति भाव। पद सात्विके सूत्रे भगवान पाणिनि मात्रा लाघवम नाद्रियते वस्तुतः लग्रहणे कर्म भावाभ्याम कर्तु रूपार्थ बोधाय बाधाय यद चद्वयम कार्यम चद्वयम कार्यम अकर्म ग्रहणम एवं अग्रे तत्र विचारः भवति। पदेन इति प्रतीकमादाय पदेन इति शब्दः आगतः कर्मग्रहणम् इति पदेन पदस्य साम्य इति नागेशस्य पदेन इति विषय चिन्तनं पद सात्विके सूत्रे भगवान मात्रा लाघवं नाद्रियते वस्तुतस्तु अत्र लघुग्रहणे कर्म भावाभ्याम कर्तृरूपार्थाबाधाय चद्वयम् अत्र करणीयम् उत्तर सूत्रे च तयोरिति वर्तते मम तु कर्मणि कृत्यर्थाभावे चाकर्मकेभ्यः इत्येव अत्र मात्रा लाघवमप्य अस्त्येव इति बोध्यम् भाष्यसूत्रानुसारेण च घटितः न्यासः कैश्चित् तथैव न्यासः दर्शितः इति एवं रूपेण नागेशभट्टेन प्रतिपादितम्। एतद्विषये अत्र लः कर्म जहाय चाकर्मकेभ्यः इति सूत्रं प्रत्याख्यातं भवति अनेन ज्ञायते। भाष्यकारः एतस्य सूत्रस्य आरंभ विषये किंचित् विशिष्टं चिन्तयति। सः कथयति अयम् अस्ति विशेषः इह लग्रहणे क्रियमाणे आनः कर्तरि सिद्धो भवति। आनः कर्तरि सिद्धो भवति तत्र पुनः कर्मग्रहणे क्रियमाणे आनः कर्तरि न प्राप्नोति। तात्पर्यं किमस्ति? ल यदा इह लग्रहणे क्रियमाणे आनः इति प्रयोगः कर्तरि सिद्धो भवति तत्र पुनः अकर्मग्रहणे क्रियमाणे आनः इति कर्तरि न प्राप्नोति। अत्र किमस्ति एतस्य स्वरूपम् आनः इत्यस्य कीदृशं स्वरूपम् अत्र भवति किञ्च तात्पर्यम् एतस्य विषये तावत् अस्माभिः चिन्तनीयमस्ति। तत्र कारणम् एवं वर्तते यत् आत्मनेपदसंज्ञत्वात् भावकर्मणः इति वचनात् भावकर्माभिधायित्वमेव स्यात् न तु कर्तृवाच्यत्वम्। शयानः इत्यादौ कर्तरि आनः न स्यात्। आनः अत्र इत्यत्र यदा शानच् प्रत्ययः भवति तदा आन् इति जायते। यथा शिङ् शयने धातोः यदा अत्र लटः शत्रुशान् च प्रथमा समानाधिकरण इति सूत्रेण अत्र शानच् प्रत्ययः भवति तो शानच् इत्यत्र आन इति अवशिष्यते। एतस्य शानच् इति प्रत्ययस्य कर्तृवाच्यत्वं वर्तते किन्तु आत्मनेपदसंज्ञात्वात् भावकर्मणि इति वचनात् भावकर्माभिधायित्वमेव स्यात् तस्य न तु कर्तृवाच्यत्वम्। फलतः कर्तृवाच्यत्वं शयान इत्यादौ कर्तरि आनः इति न स्यात्। सूत्रारंभे तु कर्तरि अपि आनः सिद्ध्यति। कथम् आनः इति तत्र कर्तरि न स्यात् इति भावकर्मणि इति सूत्रेण अत्र कर्मणि विधानं स्यात् तेन शयानः इति रूपं न भवितुमर्हेत् इति कथनस्य तात्पर्यं वर्तते। अग्रे तत्र भाष्यकारः सूत्रप्रत्याख्यानवादी मतेन कथयति तत्राप्य कर्मग्रहणे क्रियमाणे आनः कर्तरि सिद्ध्यति सिद्धो भवति। तत्रापि अर्थात् भावकर्मणोः इति सूत्रेपि अकर्मग्रहणं क्रियेत। प्रश्नः भवति कथं सिद्धं भवति? भावकर्मणोः इत्येततः यद आत्मनेपदानुक्रमणं तत्सर्वं कर्तृर्थम्।
भावकर्मणो इत्यतः यदात्मनेपदानुक्रमणम् आत्मनेपदस्य तत्र सर्वत्र अनुक्रमणं स्यात् तदा इत्थं भवितुमर्हति। तत्रापि कर्मग्रहणे क्रियमाणे आनः कर्तरि सिद्धो भवति। कथं? भावकर्मणो इत्येततः यद् आत्मनेपदानुक्रमणं तत्सर्वं कर्तृर्थम् इति स्यात्। अर्थात अनुदात तंगित इत्यादि सूत्रैः कर्तरि आत्मनेपद विधानार्थैः आनः कर्तरि शयान इत्यादौ भविष्यति इति कथनस्य आशयः। अग्रे तावत् भाष्य तत्र वार्तिककारः कथयति प्रतिशेषाद्वानः कर्तरि इति, अर्थात प्रतिषेधात् वा आनः कर्तरि भविष्यति। तत्र भावकर्मणो इत्येतत् अस्तु कर्तरि कृत इति, कर्तर्कृत एतत् भविष्यति विप्रतिषेधेन, अर्थात भावकर्मणो इत्यस्य प्राप्तिर्भवति कर्तर्कृत इत्यस्य प्राप्तिर्भवति। तो कर्तर्कृत इति सूत्रेण कर्तरि इत्येतत् भविष्यति विप्रतिषेधेन तत्र कश्चित् दोषः नास्ति इत्युक्तं वर्तते। इत्थम् अत्र तत्र किं भवति यत् अत्र प्रतिषेधात् अत्र कर्तर्कृत इत्यपि भवितुमर्हति। तेन किमायाति? भावकर्मणो तत्र इत्यस्य तंग अवकाशः यत्र कृत संज्ञाया अभावात् कर्तर्कृत इति न प्रवर्तते आस्यते पच्यते इत्यर्थः। एवं कर्तर्कृत इति विषय भी अस्ति। तो एवं अग्रे तत्र चिन्तनं भवति यत् सर्वप्रसंगस्तु सर्वेभ्यस्तु धातुभ्यः आनः कर्तरि प्राप्नोति प्रश्नेपदिभ्यो आत्मनेपदिभ्यः प्राप्नोति प्रश्नेपदिभ्यः प्राप्नोति। तर्हि एतस्य समाधानं कथं स्यात्? उच्यते नैष दोषः अनुदात्तंगित आत्मनेपदम् इत्येष योगः नियमार्थः भविष्यति। अनुदात्तंगित आत्मनेपदम् इति योगः इति सूत्रं नियमार्थो भविष्यति। अनुदात्तंगित आत्मनेपदम् न अन्यस्मात् इति नियमादानः कर्तरिस्पदिभ्यो न भविष्यति। अर्थात् एतस्मिन् विषये तत्र यच्चिन्तनं तदर्थम् अत्र अनुदात्तंगित आत्मनेपदम् इति अयं यः योगः तस्यापि नियमार्थता स्वीकरणीया। अनुदात्तंगित आत्मनेपदं न अन्यस्मात् इति नियमादानः कर्तरि प्राप्नोति। कर्तरि प्रश्नेपदिभ्यः न भविष्यत्यर्थः अनेन आयाति। अग्रे तत्र उच्यते यद्देश योगः नियमार्थः चेदुच्यते तर्हि विधि कथं स्यात्? विधिर्न प्रकल्पते आस्ते शेते इति अत्र कथं स्यात्? उच्यते अथ विध्यर्थः आनस्य नियमः न प्राप्नोति अथ वृद्ध्यर्थं मन्यते। तो एवं अग्रे किं करणीयमस्ति? तदा उच्यते यत् यद्देश योगः नियमार्थः विधिर्न प्रकल्पते। यदा अस्य योगस्य तत् नियमार्थत्वं परिकल्प्यते तर्हि विधित्वं न स्यात्। आस्ते शेते इति विसर्ज्य अग्रे तावत् अत्र चिन्तनं वर्तते यद्देव योगो नियमार्थः एवं यदस्ति यदा योगः नियमार्थः क्रियते विधिर्न प्रकल्पते आस्ते शेते इति अथ विध्यर्थः आनस्य नियमो न प्राप्नोति आसीनः शयानः इति तर्हि किं करणीयं? तदा उच्यते नेर्विष इत्येतत् इत्येवम् आद्यनुक्रमणं यदि नियमार्थं विधिर्न प्रकल्पते। नेर्विषः निपूर्वक विष धातोः अत्र किं भवति? आत्मनेपदस्य नियमनं भवति। इत्येवम् आद्यनुक्रमणं यदि नियमार्थं क्रियते तर्हि विधिर्न प्राप्नोति
भाव कर्मणो तत्र किं भविष्यति उच्यते अत्र यत् निर्विषा इत्येव आद्यनुक्रमणो यदि नियमार्थं विधिर्न प्रकल्पते अथ विध्यर्थम आनस्य नियमो न प्राप्नोति इति द्विधा स्थिति वर्तते तदर्थम एतत् सूत्रं करणीयम्। अत्रोच्यते एतस्मिन् विषये अस्तु तर्हि नियमार्थं करणीयम् ननु चोक्तं विधिर्न प्रकल्पते नियमार्थं क्रियते चेत् तस्मिन् कहते विधिश्च प्रक्षिप्तः कथं भावकरणो इत्यत्र अनुदात्तङित् इत्यत्यनुवर्तते भावकर्मणो इति सूत्रे अत्र अनुदात्तङित् आत्मपदम् इत्येतत् अनुवर्तिष्यते एतस्य अनुवृत्ति तत्र क्रियते तेन किं स्यात् तेन एकेन वाक्येन आनस्य नियमः क्रियते भावकरणो इत्यत्र तदनुवृत्त्या द्वितीयेन वाक्येन तङाम् विधिः क्रियते इत्यर्थः। अग्रे पुनः विचारः भवति यदि अनुवर्तते अर्थात यदा अनुदात्तङित् इति सूत्रम् अनुवर्तते तर्हि एवमपि अनुदात्तङित् एव भावकरणो आत्मनेपदं प्राप्नोति अन्यत्र न प्राप्नोति। तो भावकरण इत्येतेन आत्मनेपद अनुदात्तङित् इत्येतैक वाक्यतया सति सत्याम अनुवृत्तौ ततश्च अस्य मते गुरुणा अतिदिश्यते गुरुः इत्यादौ आत्मनेपदं स्यात् भूयते गम्यते शेते आस्ते इत्यत्र तु नैव स्यात् इति दुरव्यवस्था प्राप्नोति तदर्थम् एतत् करणीयम्। तस्य समाधानं वदति भाष्यकारः एवं तर्हि योग विभागः करिष्यते अनुदात्तङित् आत्मनेपदं भवति भावकर्मणो इति ततः कर्तरि इति च ततः कर्तरि आत्मनेपदं प्राप्नोति। एवं रीत्या अत्र पृथक् विभागः तत्र कृतः वर्तते तस्मिन् विषये किम् अधिकं चिन्तनीयम् इति धिया अत्र भाष्यकारः व्याख्याति। एवं तर्हि योगः करिष्यते अनुदात्तङित् आत्मनेपदम् इति ततो भावकर्मणो इति ततः कर्तरि च आत्मनेपदं भवति अनुदात्तङित् इत्येव इति तत्र नियमः भवति। तेन आस्ते शेते इति विषये भावकर्मणोः निवृत्तं ततः कर्मव्यतिहारे कर्तरि इत्येव अनुवर्तते अनुदात्तङितः इत्यपि तत्र निवृत्तं भवति इत्थम् अत्र व्याख्यातुम्। तस्मिन् विषये पुनः तत्र उच्यते यदप्युच्यते तथा निर्विषय इत्येवाद्यनुक्रमणं नियमार्थं विधिर्न प्रकल्पते इति कथयति अर्थात् विधिर्न स्यात् अनुकरणमेव स्यात्। अग्रे तत्र उच्यते अथ विध्यर्थमानस्य नियमः न प्राप्नोति तत्र किं भवति यत् एवं विचारः भवति योग विभागः करिष्यते अनुदात्तङित् आत्मनेपदम् इति एकः योगः भावकर्मणो इति द्वितीयः योगः कर्तरि इति तृतीयः योगः। तो कर्तरि च आत्मनेपदं भवति अनुदात्तङित् इत्येव अनुदात्त धातोः ङितात् धातोः तथा वर्तते। एवं रीत्या अत्र किं भवति अनुदात्तङित् आत्म इत्यनेन तत्र अनुदात्तङितो इति सूत्रत्र आस्ते शेते इति सिद्ध्यति भावकरणो इति तत्र निवृत्तं भवति तथा कर्मव्यतिहारे कर्तरि इत्येव अनुवर्तते। तत्र अनुदात्तङितः इत्यस्य निवृत्तिर्जायते तो भावकरणो इत्यत्र असंबद्धमेव अनुदात्तङित् ग्रहणं कर्तरि इत्यत्र संबध्यते इति भावः। एवं रूपेण अत्र चिन्तनं कृतं वर्तते। अग्रे तावत् भाष्यकारः पुनः कथयति यद्यपि उच्यते तद् यथा निर्विषः इति इत्येवम् आद्यनुक्रमणं यदि नियमार्थं विधिर्न प्रकल्पते अर्थात् निर्विषः निपूर्वकविषधातोः आत्मनेपदं भवति निविशते सन्मार्गम् इति तत्र प्रयोगः अपि दत्तः वर्तते।
तो इति आद्यानुकरणम यदि नियमार्थम क्रियते तत्र विधानम न स्यात् तेन अथ विध्यर्थमानस्य नियमो न प्राप्येत तद विध्यर्थमानस्य नियमः न प्राप्नोति अस्तु तर्हि विध्यर्थम अतः नियमार्थम न भवति विध्यर्थम भवति न निचोक्तमानस्य नियमो न प्राप्नोति उक्तमानस्य नियमः न प्राप्नुयात् उच्यते नैष दोषः यथैवात्र अप्राप्तः तंगः भवन्ति एवं आनेपि एवं अत्र समाहितं भगवता भाष्यकारेण ननु चोक्तमानस्य नियमः न प्राप्नोति उक्तमानस्य नियमः न प्राप्नोति उक्तस्य नियमः भवति उच्यते नैष दोषः यथैव अत्र अप्राप्ताः तंगाः भवन्ति एवं आनोपि तथैव भविष्यति आनः नाम शानचित् प्रत्यय तथैव भविष्यति अर्थात आत्मइंगित इत्यनेन आनस्य नियमात् अप्राप्ति तंगोपि भाव कर्मणो विधीयमानः निविशते इत्यत्र कर्तव्य प्राप्नुवन्ति तत्र अविशेषा निर्विशेत्यादिभिः सूत्रः तंगानाः कर्तरि विधास्यन्ते इति उच्यते। अग्रे तत्र विचारः भवति यत् सर्वत्र अप्रसंगस्तु सर्वेषु साधनेषु आनः न प्राप्नोति साधनेषु नाम कारकेषु कथम विप्रषेधात् वानः कर्तरि अर्थात कर्तरि तस्य आनः इति रूपस्य तत्र विप्रषेधात् भाव कर्मणो न स्यात् भाव कर्मणो न भवति केवलं भावे तत्र भवति कर्तर्येव यथा स्यात् कर्तरि केवलं स्यात् यह पुनर्ल ग्रहण क्रियमाणे कर्तर्कित इत्येतत् अस्तु। तो एवं अग्र अत्र विचारः प्रतिषेधात् वानः कर्तरि भाव कर्मणो न स्यात् कर्तर्येव स्यात् यह पुनर्ग्रहणे क्रियमाणे कर्तर्कृत इत्येवं तदस्तु। तो एक अग्रे तत्र विचारेण अत्र कथयति कैयटः असति अस्मिन् सूत्रे भवदुक्तेन विप्रतिषेधेन अनः कर्तर्कृत इति कर्तर्ये एव स्यात् न तु भावकर्मणो स्यात् ततश्च भूयमानं गम्यम इत्यादि प्रयोगः न भवितुमर्हेत्। इह पुनः इति प्रतीके कथयते ल इति षष्ठी तदा अस्य तिङ् भावी लकारः अवकाशः आन भावनस्य लकारस्य तत्र परत्वात् अनेन अर्थ व्यवस्था इत्थं प्रतिपादितवान्। अग्रे तावत् अत्र कैयटः कथयति सर्वप्रसंगस्तु लादेशः सर्वेषु साधनेषु प्राप्नोति शत्रुकसु च भावकर्मणोरपि प्राप्नुतः। अर्थात अत्र लादेशः सर्वेषु साधनेषु सर्वेषु कारकेषु प्राप्नोति लादेशः सर्वेषु साधनेषु प्राप्नोति शत्रि प्रत्ययः क्वसु प्रत्ययः एते केवलं भावकर्मणोरेव भवतः अन्यत्र न भवतः इति दूषणं तत्र दत्तम्। उच्यते नैष दोषः शेषात् कर्तरि परस्मैपदम् इत्येवं तौ कर्तरि ह्रियेते अर्थात् एतेषां तत्र कर्तर्यपि विधानं भवितुमर्हति। तत्र कैयटः प्रतिपादति तस्मिन् विषये शेषात् इति प्रतीकमादाय कर्तर्ये परस्मैपदम् इत्येवं नियमात् शत्रुकोषु भावकर्मणो न भविष्यतः इति भावः ल इत्यादेशापक्षयोर् षष्ठी निर्देश पक्षे आमो इति विधायमानस्य लोकोप्यमर्थ निर्देशः एवं अग्रे तावत् उच्यते यत् कर्तर्ये परस्मैत्येव नियमात् शत्रुक्वसु भावकर्मणो न भविष्यतः ल इति आदेशापेक्ष षष्ठी निर्देश पक्षे आम इति विधीयमानस्य लुकः अपि अयम् अर्थ निर्देशः अभावस्यापि आदेशत्वात् तथा च अचः परस्मैत्यत्र लोपस्यापि अजादेशस्थान भाव प्रदर्शितः लुकः अभाव रूपत्वात् कथम अर्थाभिमानम् इति चेत् तर्हि उच्यते प्रतिज्ञा प्रापितं किवादीनाम् इव प्रयोगे अश्रवणेपि लुकः अर्थवत्वमनु प्रयोगात् तु
तदर्थाभिधान व्यक्ति ही एवं रूपेण एतत्समाधानं संजातम्। अनेन किमायातम्? तो अनेन इत्यस्यति यदि लः कर्मणि च भावे च क्रमकेभ्यः इति सूत्रं नियमार्थम् आवश्यकं, तेन लकाराः तत्र सकर्मकेभ्यः धातुभ्यः कर्तरि कर्मण्येव भवन्ति, अथ च अकर्मकेभ्यः धातुभ्यः कर्तरि भावे च भवन्ति इति सिद्ध्यति। एवमेव तत्र नागेशभट्टेन कैयटेन च एतस्यैव सिद्धान्तस्य समर्थनं कृतवन्तौ। इत्थम् एतस्य सूत्रस्य विषये चिन्तनं जायते। अग्रे तावत् सूत्रमस्ति लस्य सूत्रं। तस्य लस्य सूत्र विषये किं चिन्तनमस्ति, कीदृशं तत्र चिन्तनं तत्र काशिकाकारेण विहितं। तत्र काशिकाकारदृष्ट्या तस्य चिन्तनमस्माभिः उच्यते। काशिकाकारः एतस्मिन् विषये कथयति, लस्य इति अयम् अधिकारः, अत्र लस् इत्यत्र ल घटकः यः अकारः वर्तते स उच्चारणार्थः वर्तते। लकारमात्रं स्थानित्वेन अत्र अधिक्रियते। यत् अस्मात् सूत्रात् ऊर्ध्वम् एतस्य अधिकारः भवति, तर्हि ये ये आदेशादयः भवन्ति यस्मात् ते लकारस्य स्थाने भवन्ति इति ज्ञातव्यं वर्तते। किञ्चेदं लस्य इति, तो लस्य इति अनेन किम् आयाति? दश लकाराः अनुबंध विशिष्टाः विहिताः अर्थ विशेषे काल विशेषे च ये प्राप्ताः तेषां विशेषकरान् अनुबंधान् उत्सृज्य यत् सामान्यं तद ल इति गृह्यते। अर्थात तत्र केचन लकाराः तत्र वर्तमाने भवन्ति, केचन भूते भवन्ति, केचन भविष्यति भवन्ति, तत्रापि केचन अनद्यतन भूते भवन्ति, अनद्यतन भविष्यति भवन्ति, परोक्षाद्यतन भवति, केचन तत्र संभावनायां भवन्ति। एवं रूपेण तत्र लकाराणां या स्थितिः वर्तते, तत्र लडादि घटकान् अनुबन्धान् उत्सृज्य यत् सामान्यं वर्तते तत्र लो इति वर्तते। तस्य ग्रहणम् अत्र क्रियते, तस्यैव अधिकारः। तर्हि अत्र एतेषु लकारेषु तत्र षट् लकाराः टितः सन्ति, चत्वारः ङितः सन्ति। अक्षर समाम्ना यदि पूर्वापि गृह्यन्ते तेन यथा तत्र अकारः इकारः उकारः ऋकारः एकारः ओकारः, तथैव अत्र लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् एवं रूपेण एतेषां स्वरूपम् आयाति। अथ लकार मात्रस्य ग्रहणं कस्मात् न भवति इति तत्र चिन्तनम् उपस्थापितम्। तत्र काशिकाकारः कथयति, चेत् लकार मात्रस्य ग्रहणम् अत्र स्यात् तर्हि लुनाति चुडाल इत्यपि एतेषामपि तत्र स्वरूपं ग्रहीतुं शक्यते। तस्मात् हेतोः तथा न भवति। धात्वाधिकारः अनुवर्तते, कर्त्रादयश्च विशेषकाः। धात्वाधिकारः धातोः विहिता एव वर्तन्ते तेषाम् अत्र। अत एव अत्र लुनाति इत्यत्र तस्य ग्रहणं भवति धातुत्वात्। चुडाल यतोहि धातोः धातुर्विधानं न भवति। चुडाल इत्यत्रापि यतोहि अत्र चुडाल इति शब्दः निष्पद्यते, तत्र प्रातिपदिकात् विहिता वर्तते, तत्र धात्वाधिकारः नास्ति, तत्र तस्यापि ग्रहणं भवति। इत्थं तत्र चिन्तनं संजायते। भाष्ये तावत् लादेशे सर्वप्रसंगः अविशेषात् इति वार्तिकम् आयाति। लादेशे सर्वस्य प्रसंगः, सर्वस्य नाम सर्वेषां तत्र तिङादि आदेशानां प्रसंगः भवति। तिबादीनां सर्वस्य लकारस्य आदेशः प्राप्नोति। अस्या प्राप्नोति लुनाति लभते, अस्या प्राप्नोति। किं कारणम्? अविशेषात्। अर्थात लकारः यद् यत्र कुत्रापि यादृशः लकारः तत् सर्वत्र लकारस्य ग्रहणं स्यात्। लुनाति इत्यत्र लकारस्य स्थाने स्यात्। एवं लभते इत्यत्र लकारस्य स्थाने अपि तिङादयः स्युः। तत्र सर्वस्य प्रसंगात् अविशेषेण। किं कारणम्? अविशेषात्। न हि कश्चित् विशेषः उपयति एवं भूतः लकारः गृहीतव्यः एवं जातिकस्य लकारस्य आदेशः भवन्ति। अनुपादीयमान विशेष सर्वशः प्रसंगः सर्वेषां प्रसंगः स्यात् तदा उच्यते अर्थवत् ग्रहणः सिद्धम्।
अर्थवतः लकारस्य अत्र ग्रहणं भवति न एषः अर्थवान् यतो हि अत्र लुनाति घटकः यः लकारः लभते घटकः यः लकारः सः अर्थवान् नास्ति किन्तु अत्र लट् इत्यत्र यः लकारः लुट् इत्यत्र यः लकारः लिट् इत्यत्र यः लकारः स अर्थवान् वर्तते यतो हि अनुबन्ध विनिवृत्तस्य उपस्थौ सत्याम् अत्र लकारः कर्तर्थस्य वर्तमानकालस्य च वाचकः भवति एवं रूपेण तत्र चिन्तनम् आयातम् अग्रे तावत् उच्यते अर्थवत् ग्रहणात् सिद्धमिति चेत् न वर्णग्रहणेषु अर्थवत् ग्रहणात् सिद्धमिति यत् भवतः कथनम् उच्यते तत् उचितं नास्ति यतो हि अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् अर्थवत् ग्रहणात् सिद्धमिति चेत् तन्न किं कारणो वर्णग्रहणम् इदम् यतो अर्थवत् ग्रहणे नानर्थकस्य ग्रहणं तत्र वर्णग्रहण वर्ज्यम् इत्युक्तं वर्तते वर्णग्रहणमिदं न चैतद् वर्णग्रहणेषु भवति अर्थवद्ग्रहणे नानर्थकग्रहण वर्णग्रहणे विषये अर्थवद्ग्रहणे नानर्थकग्रहणस्य एतस्य प्राप्तिर्न भवति तर्हि किं करणीयं तदा उच्यते तस्मात् विशिष्ट ग्रहणं तस्मात् विशिष्टस्य लकारस्य ग्रहणं कर्तव्यम् कस्य विशिष्टस्य लकारस्य तत्र भावकर्तृकर्माभिधायिनः लकारस्य ग्रहणम् अत्र कर्तव्यम् उच्यते न कर्तव्यम् अर्थात तस्य कथनस्य आवश्यकता नास्ति तस्य योजनस्य आवश्यकता नास्ति अर्थात लस्य इति सूत्रं वर्तते तत्सूत्रं तत्र भावाद्यर्थाभिधायिनो लस्य एवं रूपेण सूत्रं करणीयं किन्तु तथा सूत्रं न करणीयं कथं धातोः इत्यस्य अत्र अनुवृत्तिर् वर्तते तेन धातोर्भितस्य लस्य इति क्षेत्रत्र लभते इत्यत्र लुनात्यत्र यः लकारः स धातोर्विहितः नास्ति तस्य ग्रहणं स्वतः एव न वर्तते विहित विशेषणस्य च धातुग्रहणम् आश्रियते तेन अग्निचित् लभते इत्यत्र न प्राप्भवति यद्य एवमपि शाला माला मल्ल इत्यत्र प्राप्नोति यतो हि शमा मलिभ्यः औणादिकः अत्र लौ प्रत्ययः वर्तते तदा उच्यते उणादयः अव्युत्पन्नानि प्रातिपदिकानि भवन्ति अतः तेषां न ग्रहणं वर्तते एवमपि नन्दनः इत्यत्रापि यतो हि अत्र नन्दनः इत्यत्र ढौलु प्रत्ययः वर्तते न क्षम्यताम् अत्र ल्यु प्रत्ययः वर्तते ल्यु इत्यत्रापि लकारः धातुः विहितः तस्य ग्रहणं स्यात् इत् संज्ञा अत्र बाधिका भविष्यति तस्य बाधिका अत्र इत् संज्ञा भविष्यति एवं रूपेण अत्र तत्र भूयः चिन्तनं वर्तते तस्य विषये आधिक्येन वयं श्वः विचारयिष्यामः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।